seu ब्रह्मा तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूता भारत सर्वयोनिषु सङ्केया मूर्तयः सम्भवन्ति याः तासां ब्रह्म महत्योनिः अहं बीजप्रलब्धिका सर्वं प्रदस्तमयिति पुतिसम्भवा तत्र सत्त्वं निर्म गत्वा प्रकाशकमनामयम् सुखसङ्गेन चानक रजोरागात्मकम् विद्धि कृष्णासङ्गसमुद्भवम्ब्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजकर्मणि भारत ज्ञानमावृत्यतु तमः प्रमादे सञ्जयत्युता रजस्तमश्चाभिभूय स सत्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्वं रजस्तथा प्रलयं व्याधिदेहपृथोकम्यां अमरान् प्रतिपद्यते रजसि प्रलयं कर्त्वा कर्मसङ्गिषु जायते तथा प्रलीनतमसियोनिषु जायते कर्मणस्तु कृतस्यात्विकं निर्मलं फलम् रजसत्सुफलं दुःखम् अज्ञानं तमसत् फलम् सर्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहं तमसः भवतोज्ञानमेव च

पाण्डवा न द्वेष्टिप्रवृत्तानि नृतानि ना उदासीन मदासीनः विचार्यते गुणावर्तन्त इत्येव योपतिष्ठति निःखसुखस्वस्थः समयोष्टात्मकाङ्गनः तुल्यक्रिया धीरः तुल्यनिन्दात्मसंस्कृतिः मानापमानयो तुल्यः तुल्यो मित्राणि कक्षयोः सर्वारम्भपरित्यागे गुणादीतसोच्यते मां च यो विचारेण भक्तियोगेन सेवते सर्वणां समधिकैताम् य कल्पते ब्रह्मणो हि प्रतिष्ठाम् अमृतस्यातस्य च धर्मस्य च ॐमर्दनवतीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णा